अभिवादये अहमस्मि नारायण दत्त मिश्रः अत्र भवताम् अत्र भवतीनां च स्वागतं डीडी न्यूज़ वार्ता प्रसारणेस्मिन् अथ वार्ताः उरी क्षेत्रीय आतंक्याक्रमणम् अभिलक्ष्य भारतीय सेनायाः इदं वक्तव्यं समागतं यत् भीर्वाक्रमणस्य विरुद्धं समा प्रतिक्रिया तदीय कालश्च भारतेन विनिर्धारयिष्यते ध्यानास्पदमिदं यत् ह्यः आदिवसीय समुपवेशनेभ्यः पश्चात् सेनया इदं समुद्घुष्टम् एतत्पूर्वं प्रधानमन्त्रिणा वरिष्ठमन्त्रिभिः सार्धम् उच्चस्तरीयं समुपवेशनं समनुष्ठितं यत्र साम्प्रतिकस्थितेः सूचनायाः सह पाकिस्तानं विरुद्ध कीदृग् आचरणं विधेयम् इति सविशेषं विमृष्टं गतम् प्रधानमन्त्री नरेन्द्रमोदी राष्ट्रपतिं प्रणव मुखर्जिनम् अमेलीत् असौ उरी क्षेत्रीयातङ्क्याक्रमणसम्बद्धं सर्वं घटनाक्रमं राष्ट्रपतये व्यज्ञापयत् एतदातङ्क्याक्रमणम् उद्दिश्य प्रधानमन्त्रिणः राष्ट्रपतेश्च मेलनमिदम् अतीव महत्वास्पदम् इति आमान्यते उपराष्ट्रपतिना हामिद अंसारिणा उरी क्षेत्रीयातङ्क्याक्रमणं भर्त्स्यता आतङ्कवादस्य विरुद्धं सविशेषं प्रत्युत्तरं प्रदातुं समध्यर्थितम् बिहारे मधुपनी जनपदे एकस्य बसयानस्य तडागे निपतनकारणात् पञ्चत्रिंशत् यात्रिणः कालग्रासीभूताः मधुबनीतः सीतामढीं प्रतिगच्छत् बसयानमिदं बसैठा ग्रामं निकषा असन्तुलनकारणात् एकस्मिन् गहने तडागे विपर्यस्तं प्रशासनेन सुरक्षासाहाय्यकार्याणि प्रवर्त्यन्ते इमां घटनामभिलक्ष्य प्रधानमन्त्रिणा गभीरः शोकः प्रकटितः सीरिया सेनया समुद्घुष्टं यत् देशे सम्प्रति सङ्घर्षविरामकालः समाप्तः एलेप्पो नगरे विद्रोहिभिः नियन्त्रितक्षेत्रेषु पुनरपि वायवीयाक्रमणं प्रारब्धं सीरिया सेनारोपः अयं यत् विद्रोहिभिः वारं वारं सङ्घर्षविरामोल्लङ्घनं विहितं ध्येयमिदं यत् सङ्घर्षविरामोल्लङ्घनं विगतसप्ताहात् समाचरितं वर्तते एतन्मध्ये विद्रोहिणामपि सीरिया प्रशासने समानः एव आरोपः समनुष्ठितः संयुक्तराष्ट्रस्य कथ्यमिदं यत् सीरिया प्रशासनद्वारा साहाय्यसामग्रीणां प्रापणस्य मार्गः बाधितोऽस्ति यद्यपि एषः सन्देहः एको महत्त्वपूर्णो भागो अवर्तत सम्प्रति द्रुतवार्ताः सर्वोच्च न्यायालयेन राष्ट्रिय जनता दलस्य नेत्री शहाबुद्दीनाय पटना उच्च न्यायालय द्वारा प्रदत्तां प्रत्याभूतिं विरुध्य प्रस्तुतां समाह्वानात्मिकां याचिकाम् अभिलक्ष्य शहाबुद्दीनं प्रति सूचना प्रेषिता तस्य प्रत्याभूतिं विरुध्य सर्वोच्च न्यायालये शुक्रवासरे याचिका प्रस्तुता आसीत् कावेरी पर्यवेक्षण समित्या कर्णाटकात् तमिलनाडु राज्याय श्वः प्रभृति आगामि 10 दिनं यावत् प्रतिदिनं 3000 क्यूसेक् मितं जलं प्रदातुं निर्दिष्टम् दिल्ल्यां समितेः उपवेशनानन्तरं विषयेऽस्मिन् निर्णयो विहितः समाजवादी पार्टीति दले प्रवर्तमान विवादः पुनः गभीरो भविष्यति इत्याशङ्क्यते नवनियुक्त प्रदेशाध्यक्षेण शिवपाल सिंह यादवेन गतदिने अखिलेश यादवस्य 7 समर्थकाः दलान् निष्कासिताः दिल्ल्याः उपमुख्यमन्त्रिणः मनीष सिसोदियां लक्ष्यीकृत्य एकेन युवकेन मसि प्रक्षिप्ता आरक्षिभिः युवकः निगृहीतः केन्द्रीय मानव संसाधन विकास मन्त्री प्रकाश जावडेकरः गुवाहाटी नगरस्थे भारतीय प्रौद्योगिकी संस्थाने गतदिने परम ईशान इत्याख्यस्य सुपर कम्प्यूटर इति विशिष्ट सङ्गणकस्य शुभारम्भं कृतवान् सङ्गणकमिदं देशस्य सशक्त सङ्गणकेषु एकम् असमे काजीरङ्गा अभयारण्ये अतिक्रमणम् अपाकर्तुं सम्प्राप्तम् आरक्षिबलम् अभिलक्ष्य कृषिमुक्ति सङ्ग्राम समितेः नेतुः अखिल गोगोई इत्यस्य नेतृत्वे आक्रमणकारिभिः आक्रमणं विहितम् आक्रमणेऽस्मिन् एकां महिलां समेत्य द्वौ जनौ मृतौ चतुर्दशारक्षिणः समेत्य कतिपयः गभीररूपेण आहताः सञ्जाताः बलोच रिपब्लिकन् पार्टीति दलस्य नेता ब्रह्मदागभुक्ति भारते शरणं ग्रहीष्यति तेनोदीरितं यत् असौ एतदर्थं जिनेवानगरे भारतीयदूतावासेन सह सम्पर्कं साधयिष्यति संयुक्तराष्ट्रमहासचिवेन बानकीमोनेन उत्तरकश्मीरे उरिस्थिते सैन्यशिबिरे दुरापादितम् आतङ्क्याक्रमणं विनिन्दितम् तेनोदीरितं यत् घटनायाः षड्यन्त्रकर्तारः न्यायस्य समक्षम् उपस्थापयिष्यन्ते रूसदेशे सम्पन्नेषु संसदीय निर्वाचनेषु राष्ट्रपतेः व्लादिमीर पुतिनस्य दलेन विजयः अधिगतः शासनाधिरूढेन युनैटेड् रशिया दलेन बहुमतम् अधिगतम् लक्षशः शरणार्थिनां विस्थापितानां च समस्याः विचारयितुं संयुक्तराष्ट्रमहासभया प्रथमवारं राष्ट्राध्यक्षाणां प्रशासनानां च सम्मेलनं समाकारितमस्ति द्वितीयविश्वयुद्धस्य अनन्तरं प्रथमवारं बृहत्संख्यायां जनाः स्वीयगृहाणि परित्यक्तुं विवशीभूताः वार्तासंस्करणमेतत् सम्पद्यते अधुना अभिनववार्ताः पुनः समादाय उपस्थास्यामः भूयात् तावत् शुभं मङ्गलम्